नमस्कारः। दशमकक्ष्यायाः मणिका इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं द्वितीयपाठस्य प्रथमं भागं पठामः। पाठस्य नाम अस्ति आज्ञा गुरूणां हि अविचारणीया। प्रियाः छात्राः, कोऽपि मनुष्यः जन्मसमये एव ज्ञानवान् न भवति। गृहे कुटुम्बजनाः, विद्यालये शिक्षकाः च स्वानुभवेन यथा समयं तं बोधयन्ति, पाठयन्ति, प्रेरयन्ति च। अतः एते सर्वेऽपि जनाः अस्माकं गुरवः भवन्ति। गुरूणां वचनं सर्वैः सर्वदा श्रद्धया श्रवणीयम्। आज्ञापालनं च विनम्रतया करणीयम्। प्रथमं वयं पाठशीर्षकस्य अर्थं पश्यामः। आज्ञा गुरूणां हि अविचारणीया। अधुना पदपरिचयं शब्दार्थान् च पश्यामः। आज्ञा इत्यत्र आज्ञा इति आकारान्तस्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति, अर्थात् आदेशः। गुरूणाम् इत्यत्र गुरु इति उकारान्तपुल्लिङ्गशब्दः, षष्ठी विभक्तिः, एकवचनम् अस्ति, अर्थात् श्रेष्ठानाम्। हि इति अव्ययपदम्, अर्थात् निश्चयेन अथवा निश्चितरूपेण। अविचारणीया इत्यत्र अविचारणीया इति आकारान्तस्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति, अर्थात् विचारं विना एव पालनीया इति। अधुना अवबोधनशैलीमाध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। का अविचारणीया? आज्ञा अविचारणीया। केषाम् आज्ञा अविचारणीया? गुरूणाम् आज्ञा अविचारणीया। किं गुरूणाम् आज्ञा निश्चयेन अविचारणीया? आम्, गुरूणाम् आज्ञा निश्चयेन अविचारणीया। गुरूणाम् आज्ञायाः उपरि विचारः न करणीयः। तेषाम् आज्ञा सहर्षं सर्वदा पालनीया। मित्राणि, पाठस्य प्रारम्भे एकः संवादः प्रचलति। संवादमाध्यमेन वयं पाठविषये ज्ञास्यामः। अधुना वयं संवादं पठामः। संवादः। अद्य शिक्षकदिवसः। आचार्यमहोदयः प्रविशति। शिष्याः गुरुवन्दनां कुर्वन्ति। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अहो, अतिमधुरः स्वरः। वत्साः, भवन्तः जानन्ते किम्? अत्र कस्मै प्रणामः क्रियते? तस्मै श्रीगुरवे नमः। अत्र तु गुरुवे एव प्रणामः क्रियते। शोभनम्। गुरुः इति पदस्य कोऽर्थः? ननु आचार्य एव। शोभनम्। परं भवन्तः जानन्ते किम्? गुरुः पदस्य अन्येऽपि अर्थाः भवन्ति। किम्? अस्य अन्येऽपि अर्थाः भवन्ति? आम्, पदानुशीलनीं दृष्ट्वा वदन्तु। ज्ञानवृद्धः, आदरणीयः, गरिष्ठः। आम्, ज्ञातव्यं यत् ज्ञानवृद्धः यदि बालोऽपि स्यात् सोऽपि पूजनीयः। आम्, अस्माभिः पठितम् अपि। अष्टावक्रस्तु 12 वर्षीय एव आसीत्, परन्तु सर्वैः वन्द्यः जातः।
साधु, एवं युष्मासु अपि कश्चित् स्वविद्यया ज्ञानेन च गुरुः भवितुं शक्नोति। किं सत्यम्? आम्, श्रावयामि एकां कथां यत्र वानराणां वरिष्ठस्य यूथपतेः उपदेशम् अवमत्य वानराः दुःखिनः भवन्ति। श्रोतुमिच्छामः। द्वितीयः पाठः। आज्ञा गुरूणां हि अविचारणीया। कस्मिंश्चित् नगरे चन्द्रो नाम भूपतिः प्रतिवसति स्म। तस्य पुत्राः वानरक्रीडारताः वानरयूथं नित्यमेव विविधैः भोज्यपदार्थैः पुष्टिं नयन्ति स्म। तस्मिन् राजगृहे बालवाहनयोग्यं मेषयूथम् आसीत्। तेषां मेषाणां मध्ये एको मेषः जिह्वालोलुपतया अहर्निशं महानसं प्रविश्य यत् पश्यति तद् भक्षयति। ते च सूपकाराः यत्किञ्चित् काष्ठं मृण्मयं भाजनं कांस्यताम्रपात्रं वा पश्यन्ति तेन तम् आशु ताडयन्ति स्म। मेषस्य सूपकाराणां कलहं च अवेक्ष्य नीतिविदाम् अग्रणीः वानरयूथपतिः अचिन्तयत्, एतेषां कलहो न वानराणां हिताय। एवं विचार्य स यूथपः सर्वान् कपीन् आहूय रहसि अवदत्, सूपकाराणां मेषेण सह एषः कलहः नूनं भवतां विनाशकारणं भविष्यति। उक्तं हि। तस्मात् स्यात् कलहो यत्र गृहे नित्यमकारणः तद्गृहं जीवितं वाञ्छन् दूरतः परिवर्जयेत्। ततः सर्वेषां संशयो न भवेत्। तदेतत् राजभवनं परित्यज्य वनं गच्छामः। यतः कलहान्तानि हर्म्याणि कुवाक्यान्तं च सौहृदम् पुराजान्तानि राष्ट्राणि कुकर्मान्तं यशो नृणाम्। तस्य वचनम् अश्रद्धेयं मत्वा मदोद्धताः कपयः प्रहस्य अवदन्, भो, किमिदम् उच्यते? न वयं स्वर्गसमानोपभोगान् विहाय अटव्यां क्षारतिक्तकषायकटुरूक्षफलानि भक्षयिष्यामः। तच्छ्रुत्वा साश्रुनयनो यूथपतिः सगद्गदम् उक्तवान्, रसनास्वादलुब्धाः यूयम् अस्य सुखस्य कुपरिणामं न जानीथ। अहं तु वनं गच्छामि। अथ अन्यस्मिन् अहनि समेषो यावत् महानसं प्रविशति तावत् सूपकारेण अर्धज्वलितकाष्ठेन ताडितः। उरुणाप्रचुरः मेषः वह्निना जाज्वल्यमानशरीरः निकटस्थाम् अश्वशालां प्रविशति। दाहवेदनया च भूमौ लुठति। तस्य क्षितौ प्रलुठतः तृणेषु वह्निज्वालाः समुत्थिताः।
ज्वालमालाकुलाः अश्वाः प्राणत्राणाय इतस्ततः अधावन्। तेषु केचित् दग्धाः, केचित् अर्धदग्धाः, केचन च पञ्चत्वं गताः। दग्धां हयशालां विज्ञाय सविषादः राजा शालिहोत्रज्ञान् वैद्यान् आहूय अपृच्छत्, हा दग्धाः मे घोटकाः, कथं रक्षणीयाः? सपदि उपायः क्रियताम्। तदा राजवैद्यः प्रोवाच, कपीनां मेदसा दोषो वह्निदाः समुद्भवः अश्वानां नाशमभ्येति तमः सूर्योदये यथा। यथोचितं क्रियताम् इति राजादेशं श्रुत्वा सर्वे भयत्रस्ताः कपयः अचिन्तयन्, हा हताः वयम्, अवधीरिताः अस्माभिः गुरुजनोपदेशाः। उक्तं हि मित्ररूपाः हि रिपवः सम्भाष्यन्ते विचक्षणैः ये हितं वाक्यमुत्सृज्य विपरीतोपसेविनः। मित्राणि, अधुना वयम् अस्य पाठस्य प्रत्येकं वाक्यं सविवरणं पठामः। प्रथमं वाक्यम् अस्ति, कस्मिंश्चित् नगरे चन्द्रो नाम भूपतिः प्रतिवसति स्म। अधुना अस्य पदपरिचयं शब्दार्थाञ्च जानीमः। कस्मिंश्चित् इत्यत्र कस्मिन् चित् इति विच्छेदः वर्तते। एतत् अव्ययपदम् अस्ति, अर्थात् कुत्रचित्। नगरे इत्यत्र नगर इति अकारान्तनपुंसकलिङ्गशब्दः, सप्तमी विभक्तिः, एकवचनम् अस्ति, अर्थात् पुरे। चन्द्रो अर्थात् चन्द्रः इत्यत्र चन्द्र इति अकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति, अर्थात् चन्द्रः। एतत् संज्ञापदम्। नाम इत्यत्र नामन् इति नकारान्तनपुंसकलिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनं वर्तते, अर्थात् नामकः। भूपतिः इत्यत्र भूपति इति इकारान्तपुल्लिङ्गशब्दः, प्रथमा विभक्तिः, एकवचनम् अस्ति, नृपतिः इत्यर्थः। प्रतिवसति इत्यत्र प्रति उपसर्गः, वस् धातुः, लट्लकारः, प्रथमपुरुषः, एकवचनम् अस्ति, वासं करोति इत्यर्थः। स्म इति अव्ययपदम् अस्ति, आसीत् इति अर्थः। अधुना अवबोधनशैलीमाध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। कः प्रतिवसति स्म? भूपतिः प्रतिवसति स्म। किं नाम भूपतिः प्रतिवसति स्म? चन्द्रः नाम भूपतिः प्रतिवसति स्म। कुत्र प्रतिवसति स्म? कस्मिंश्चित् नगरे प्रतिवसति स्म। कथां कः श्रावयति? कथाम् आचार्यः श्रावयति। आचार्यः कान् प्रति कथां श्रावयति? आचार्यः छात्रान् प्रति कथां श्रावयति। चन्द्रः इति पदस्य विशेषणं किम्? चन्द्रः इति पदस्य विशेषणं भूपतिः इति अस्ति।
भूपतिः इति पदस्य विशेष्यपदं किम्? भूपतिः इति पदस्य विशेष्यपदं चन्द्रः इति अस्ति। नगरे इति पदस्य विशेषणपदं किम्? नगरे इति पदस्य विशेषणपदं कस्मिंश्चित् इति। कस्मिंश्चित् इत्यस्य विशेष्यपदं किम्? कस्मिंश्चित् इत्यस्य विशेष्यपदं नगरे इति अस्ति। अग्रिमं वाक्यम् अस्ति तस्य पुत्राः वानरक्रीडारताः वानरयूथं नित्यमेव विविधैः भोज्यपदार्थैः पुष्टिं नयन्ति स्म। अधुना पदपरिचयं शब्दार्थाञ्च जानीमः। तस्य इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः षष्ठीविभक्तिः एकवचनम् अस्ति, अर्थात् राज्ञः चन्द्रस्य। पुत्राः इत्यत्र पुत्र इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् तनयाः अथवा सुताः। वानरक्रीडारताः इत्यत्र वानरक्रीडारत इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् वानरैः सह क्रीडायां लग्नाः। वानरयूथम् इत्यत्र वानरयूथ इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् वानराणां समूहम्। नित्यमेव इत्यत्र नित्यम् एव इति विच्छेदः। एतत् अव्ययपदम् अस्ति, अर्थात् प्रतिदिनमेव। विविधैः इत्यत्र विविध इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः बहुवचनम् अस्ति, अर्थात् विभिन्नैः अथवा भिन्नभिन्नप्रकारकैः। भोज्यपदार्थैः इत्यत्र भोज्यपदार्थ इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः बहुवचनम् अस्ति, अर्थात् खाद्यपदार्थैः अथवा खाद्यवस्तुभिः। पुष्टिम् इत्यत्र पुष्टि इति इकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् पोषणम्। नयन्ति इत्यत्र नी धातुः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति, अर्थात् नयनं कुर्वन्ति। अधुना अवबोधनशैलीमाध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। कस्य पुत्राः वानरक्रीडारताः? राज्ञः चन्द्रस्य पुत्राः वानरक्रीडारताः। पुत्राः किं कुर्वन्ति स्म? पुत्राः पुष्टिं नयन्ति स्म। किं पुष्टिं नयन्ति स्म? वानरयूथं पुष्टिं नयन्ति स्म। कदा पुष्टिं नयन्ति स्म? नित्यमेव हि पुष्टिं नयन्ति स्म। कैः पुष्टिं नयन्ति स्म? भोज्यपदार्थैः पुष्टिं नयन्ति स्म। कीदृशैः भोज्यपदार्थैः पुष्टिं नयन्ति स्म? विविधैः भोज्यपदार्थैः पुष्टिं नयन्ति स्म। पुत्राः इति पदस्य विशेषणपदं किम्? पुत्राः इति पदस्य विशेषणपदं वानरक्रीडारताः इति। वाक्ये तस्य इति पदं कस्य कृते प्रयुक्तम्? वाक्ये तस्य इति पदं राज्ञः चन्द्रस्य कृते प्रयुक्तम्। विविधैः इति पदस्य विशेष्यपदं किम्? विविधैः इति पदस्य विशेष्यपदं भोज्यपदार्थैः इति। अग्रिमं वाक्यम् अस्ति तस्मिन् राजगृहे बालवाहनयोग्यं मेषयूथम्
तस्मिन् इत्यत्र तद् इति दकारान्तसर्वनामनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् तत्र। राजगृहे इत्यत्र राजगृह इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् राजभवने। बालवाहनयोग्यम् इत्यत्र बालवाहनयोग्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् बालान् स्वोपरि उपावेश्य अत्र तत्र भ्रामणे समर्थम् इति। मेषयूथम् इत्यत्र मेषयूथ इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् मेषाणां समूहः अथवा भेडकसमूहः। आसीत् इत्यत्र अस् धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् अभवत्। अधुना अवबोधनशैलीमाध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। कस्य राजगृहम् अर्थात् राजभवनम् आसीत्? राज्ञः चन्द्रस्य राजगृहम् आसीत्। राज्ञः चन्द्रस्य राजगृहे किमासीत्? राज्ञः चन्द्रस्य राजगृहे मेषयूथम् आसीत्। कीदृशं मेषयूथम् आसीत्? बालवाहनयोग्यं मेषयूथम् आसीत्। राजगृहं कुत्र आसीत्? राजगृहं नगरे आसीत्। वाक्ये सर्वनामपदं किमस्ति? वाक्ये सर्वनामपदं तस्मिन् इति अस्ति। राजगृहे इति पदस्य विशेषणपदं किम्? राजगृहे इति पदस्य विशेषणपदं तस्मिन् इति अस्ति। अग्रिमं वाक्यम् अस्ति तेषां मेषाणां मध्ये एको मेषः जिह्वालोलुपतया अहर्निशं महानसं प्रविश्य यत् पश्यति तद् भक्षयति। अधुना पदपरिचयं शब्दार्थाञ्च जानीमः। तेषाम् इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति, अर्थात् मेषाणाम्। मेषाणाम् इत्यत्र मेष इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति, अर्थात् भेडकानाम्। मध्ये इत्यत्र मध्य इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् मण्डले। जिह्वालोलुपतया इत्यत्र जिह्वालोलुपता इति आकारान्तस्त्रीलिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् रसनालोभेन। जिह्वायाः लोलुपता जिह्वालोलुपता, तया जिह्वालोलुपतया इति विग्रहः। अहर्निशम् इत्यत्र अहश्च निशाच इति अहर्निशम् इति विग्रहः अस्ति। एतत् अव्ययपदम् अस्ति, अर्थात् अहोरात्रम् इति। महानसम् इत्यत्र महानस इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् पाकशालाम्। प्रविश्य इत्यत्र प्र उपसर्गपूर्वक विश् धातुः ल्यप्रत्ययः अव्ययपदम् अस्ति, अर्थात् प्रवेशं कृत्वा इति। पश्यति इत्यत्र दृश् धातुः लट्लकारः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् अवलोकनं करोति। भक्षयति इत्यत्र भक्ष् धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति,
अर्थात् खादति। अधुना अवबोधनशैली माध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। मेषः किं करोति? मेषः यत् पश्यति तत् भक्षयति। मेषः किं कृत्वा भक्षयति? मेषः महानसं प्रविश्य भक्षयति। कदा महानसं प्रविश्य भक्षयति? अहर्निशं महानसं प्रविश्य भक्षयति। कया अर्थात् केन कारणेन अहर्निशं महानसं प्रविशति? जिह्वालोलुपतया अहर्निशं महानसं प्रविशति। मेषसमूहात् एकः मेषः कं प्रविशति? मेषसमूहात् एकः मेषः महानसं प्रविशति। अस्मिन् वाक्ये क्रियापदं किमस्ति? अस्मिन् वाक्ये पश्यति, भक्षयति च इति क्रियापदद्वयम् अस्ति। तेषाम् इति सर्वनामपदं केषां कृते प्रयुक्तम्? तेषाम् इति सर्वनामपदं मेषाणां कृते प्रयुक्तम्। मित्राणि, अग्रिमं वाक्यं पश्यामः। ते च सूपकाराः यत्किञ्चित् काष्ठं मृण्मयं भाजनं कांस्यताम्रपात्रं वा पश्यन्ति तेन तम् आशु ताडयन्ति स्म। अधुना पदपरिचयं शब्दार्थाञ्च पश्यामः। सूपकाराः इत्यत्र सूपकार इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् पाचकाः। यत् इत्यत्र यद् इति दकारान्तसर्वनामनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् किमपि इति। किञ्चित् इति अव्ययपदम् अस्ति, अर्थात् किमपि। काष्ठम् इत्यत्र काष्ठ इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् दण्डादि। मृण्मयम् इत्यत्र मृण्मय इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् मृत्तिकया निर्मितम्। भाजनम् इत्यत्र भाजन इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् पात्रम्। कांस्यपात्रम् इत्यत्र कांस्यपात्र इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् कांस्यस्य पात्रम्। ताम्रपात्रम् इत्यत्र ताम्रपात्र इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् ताम्रस्य पात्रम्। पश्यन्ति इत्यत्र दृश् धातोः पश् आदेशः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति, अर्थात् अवलोकन्ते। तेन इत्यत्र तद् इति दकारान्तसर्वनामनपुंसकलिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् पात्रेण इति। तम् इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् मेषम्। आशु इति अव्ययपदम् अस्ति, अर्थात् शीघ्रम्। ताडयन्ति इत्यत्र तड् धातुः लट्लकारः प्रथमपुरुषः बहुवचनम् अस्ति, अर्थात् मारयन्ति। स्म इति अव्ययपदम् अस्ति। मित्राणि, अधुना अवबोधनशैलीमाध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। सूपकाराः किं कुर्वन्ति स्म? सूपकाराः
ताडयन्ति स्म। सूपकाराः कथं ताडयन्ति स्म? सूपकाराः आशु ताडयन्ति स्म। सूपकाराः केन वस्तुना ताडयन्ति स्म? यत्किञ्चित् वा पश्यन्ति तेन वस्तुना ताडयन्ति स्म। यत्किञ्चित् कुत्र पश्यन्ति? यत्किञ्चित् महानसे पश्यन्ति। यत्किञ्चित् अर्थात् किम्? काष्ठं, मृण्मयं भाजनं, कांस्यपात्रं, ताम्रपात्रम् इति। ते इति सर्वनामपदं केषां कृते प्रयुक्तम्? ते इति सर्वनामपदं सूपकाराणां कृते प्रयुक्तम्। सूपकाराः कं ताडयन्ति स्म? सूपकाराः मेषं ताडयन्ति स्म। अग्रिमं वाक्यम् अस्ति मेषस्य सूपकाराणां च कलहम् अवेक्ष्य नीतिविदाम् अग्रणीः वानरयूथपतिः अचिन्तयत्। एतेषां कलहो न वानराणां हिताय। अधुना पदपरिचयं शब्दार्थाञ्च अवगच्छामः। मेषस्य इत्यत्र मेष इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् भेडकस्य। सूपकाराणाम् इत्यत्र सूपकार इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति, अर्थात् पाचकानां। कलहम् इत्यत्र कलह इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् विवादम्। अवेक्ष्य इत्यत्र अव उपसर्गपूर्वकम् ईक्ष् इति धातुः ल्यप्रत्ययः अस्ति, अर्थात् दृष्ट्वा इति। नीतिविदाम् इत्यत्र नीतिविद् इति दकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति, अर्थात् नीतिशास्त्रज्ञानाम्। अग्रणीः इत्यत्र अग्रणी इति ईकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् प्रमुखः। वानरयूथपतिः इत्यत्र वानरयूथपति इति इकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् वानरसेनायाः अध्यक्षः अथवा कपीशः इति। अचिन्तयत् इत्यत्र चिन्त् इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति। व्यचारयत् अथवा विचारं कृतवान् इति अर्थः। एतेषाम् इत्यत्र एतद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति, अर्थात् एषाम् अथवा मेषस्य पाचकानां च इति। कलहः इत्यत्र कलह इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् विवादः। न इति अव्ययपदम् अस्ति, मा अथवा नैव इत्यर्थः। वानराणाम् इत्यत्र वानर इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति, अर्थात् कपीनाम्। हिताय इत्यत्र हित इति अकारान्तनपुंसकलिङ्गशब्दः चतुर्थी विभक्तिः एकवचनम् अस्ति, कल्याणाय इत्यर्थः। अधुना अवबोधनशैली माध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। कः अचिन्तयत् अर्थात् कः चिन्तनं कृतवान्? वानरयूथपतिः अचिन्तयत्। कीदृशः वानरयूथपतिः अचिन्तयत्? अग्रणीः वानरयूथपतिः अचिन्तयत्। केषाम् अग्रणीः अचिन्तयत्? नीतिविदाम् अग्रणीः अचिन्तयत्। किं कृत्वा अचिन्तयत्? अवेक्ष्य
अचिन्तयत्। कम् अवेक्ष्य अचिन्तयत्? कलहम् अवेक्ष्य अचिन्तयत्। केषां कलहम् अवेक्ष्य अचिन्तयत्? मेषस्य सूपकाराणां च कलहम् अवेक्ष्य अचिन्तयत्। वानरयूथपतिः किम् अचिन्तयत्? वानरयूथपतिः एतेषां कलहो न वानराणां हिताय इति अचिन्तयत्। वानरयूथपतिः इति पदस्य विशेषणपदं किम्? वानरयूथपतिः इति पदस्य विशेषणपदम् अग्रणीः इति अस्ति। अधुना अग्रिमं वाक्यं पश्यामः। एवं विचार्य स यूथपः सर्वान् कपीन् आहूय रहसि अवदत्। सूपकाराणां मेषेण सह एषः कलहः नूनं भवतां विनाशकारणं भविष्यति। अधुना पदपरिचयं शब्दार्थान् च पश्यामः। एवम् इति अव्ययपदम् अस्ति, अर्थात् इत्थम्। विचार्य इत्यत्र वि उपसर्गः चर् धातुः ल्यप्रत्ययः अस्ति। विचिन्त्य इत्यर्थः। यूथपः इत्यत्र यूथप इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् समूहरक्षकः। कपीन् इत्यत्र कपि इति इकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः बहुवचनम् अस्ति, अर्थात् वानरान्। आहूय इत्यत्र आङ् उपसर्गः ष्वेञ् धातुः ल्यप्रत्ययः अस्ति, अर्थात् आह्वानं कृत्वा। रहसि इत्यत्र रहस् इति सकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, एकान्ते इत्यर्थः। अवदत् इत्यत्र वद् इति धातुः लङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् अकथयत्। मेषेण इत्यत्र मेष इति अकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति, अर्थात् भेडकेन। सः इति अव्ययपदम् अस्ति, साकम् इत्यर्थः। नूनम् इति अव्ययपदम्, अर्थात् निश्चयेन। विनाशकारणम् इत्यत्र विनाशकारण इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् नाशस्य कारणम्। भविष्यति इत्यत्र भूधातुः दृट्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् होगा इति हिन्द्यर्थः। अधुना अवबोधनशैली माध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। कः अवदत् अर्थात् कः उक्तवान्? सः यूथपः अवदत्। यूथपः कथम् अवदत्? यूथपः विचार्य अवदत्। पुनः कथम् अवदत्? पुनः आहूय अवदत्। कान् आहूय अवदत्? सर्वान् कपीन् आहूय अवदत्। कुत्र अवदत्? रहसि अवदत्। किं भविष्यति? विनाशकारणं भविष्यति। केषां विनाशकारणं भविष्यति? भवताम् अर्थात् वानराणां विनाशकारणं भविष्यति। किं नूनं भवतां विनाशकारणं भविष्यति? आम्, नूनं भवतां विनाशकारणं भविष्यति। कः विनाशकारणं भविष्यति? एषः कलहः विनाशकारणं भविष्यति। केषां केन सह एषः कलहः विनाशकारणं भविष्यति? सूपकाराणां मेषेण सह एषः कलहः विनाशकारणं भविष्यति। अग्रिमः श्लोकः अस्ति
तस्मात् स्यात् कलहो यत्र गृहे नित्यमकारणः तद्गृहं जीवितं वाञ्छन् दूरतः परिवर्जयेत्। अधुना पदच्छेदं पश्यामः। तस्मात् स्यात् कलहः यत्र गृहे नित्यम् अकारणः तत् गृहं जीवितं वाञ्छन् दूरतः परिवर्जयेत्। अधुना अन्वयं पश्यन्तु। तस्मात् यत्र गृहे नित्यम् अकारणः कलहः स्यात् जीवितं वाञ्छन् तद्गृहं दूरतः परिवर्जयेत्। अधुना भावार्थं पश्यामः। यः मनुष्यः स्वकीयं जीवनं सुखमयं कर्तुम् इच्छति सः तद्गृहं नित्यं त्यजेत् यस्मिन् गृहे प्रतिदिनं कारणं विना एव सर्वदा कलहः भवति। अधुना आङ्ग्लार्थं पश्यामः। One who wishes to live his life purposefully shall keep far away from that house in which always people quarrel without any reason. अधुना पदपरिचयं शब्दार्थाञ्च जानीमः। तस्मात् इत्यत्र तद् इति दकारान्तसर्वनामपुल्लिङ्गशब्दः पञ्चमी विभक्तिः एकवचनम् अस्ति, अर्थात् ततः। यत्र इति अव्ययपदम् अस्ति, अर्थात् यस्मिन् स्थाने। गृहे इत्यत्र गृह इति अकारान्तनपुंसकलिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् भवने। नित्यम् इति अव्ययपदम् अस्ति, अर्थात् सर्वदा। अकारणः इत्यत्र अकारण इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कारणं विना। कलहः इत्यत्र कलह इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् विवादः। स्यात् इत्यत्र अस् धातुः विधिलिङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् भवेत्। जीवितम् इत्यत्र जीविता इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् जीवनम्। वाञ्छन् इत्यत्र वाञ्छ् धातुः शत्रुप्रत्ययः पुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् इच्छन्। दूरतः इत्यत्र दूर इति अकारान्तनपुंसकलिङ्गशब्दः तसिल् प्रत्ययः पञ्चमी विभक्तिः इत्यर्थे अस्ति, अर्थात् दूरात्। परिवर्जयेत् इत्यत्र परि उपसर्गः वर्ज् धातुः विधिलिङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् परित्यजेत्। अधुना अवबोधनशैली माध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। कः स्यात्? कलहः स्यात्। कीदृशः कलहः स्यात्? अकारणः कलहः स्यात्। कदा अकारणः कलहः स्यात्? नित्यम् अकारणः कलहः स्यात्। तदा किं करणीयम्? तदा तद्गृहं त्यजनीयम्। तदा तद्गृहं केन त्यजनीयम्? यः जीवितुम् इच्छति तेन त्यजनीयम्। इमं श्लोकं कः कथयति? इमं श्लोकं वानरयूथपः कथयति। वानरयूथपः कान् प्रति कथयति? वानरयूथपः वानरान् प्रति कथयति। अग्रिमं वाक्यम् अस्ति, ततः सर्वेषां संशयो न भवेत्। तदेतत् राजभवनं परित्यज्य वनं गच्छामः। अधुना
पदपरिचयं शब्दार्थान् च पश्यामः। ततः इत्यत्र तद् इति दकारान्तसर्वनामशब्दः तसिल् प्रत्ययः अस्ति, अर्थात् तस्मात् इति। सर्वेषाम् इत्यत्र सर्व इति अकारान्तसर्वनामपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति, अर्थात् समस्तानां। संक्षयः इत्यत्र संक्षय इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् विनाशः। न इति अव्ययपदम् अस्ति, अर्थात् मा अथवा नैव। भवेत् इत्यत्र भूधातुः विधिलिङ्लकारः प्रथमपुरुषः एकवचनम् अस्ति, अर्थात् जायेत इति। तत् इत्यत्र हेत्वर्थकम् अव्ययपदम् अस्ति, अर्थात् तस्मात् कारणात्। एतत् इत्यत्र एतद् इति दकारान्तनपुंसकलिङ्गसर्वनामशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् इदम्। राजभवनम् इत्यत्र राजभवन इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् राजप्रासादम्। परित्यज्य इत्यत्र परि उपसर्गः त्यज धातुः ल्यप्रत्ययः अस्ति, अर्थात् त्यक्त्वा। वनम् इत्यत्र वन इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् अरण्यम्। गच्छामः इत्यत्र गम् धातुः लट्लकारः उत्तमपुरुषः बहुवचनम् अस्ति, अर्थात् चलामः। अधुना अवबोधनशैलीमाध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। भवेत् अर्थात् भवतु। किं न भवेत्? संक्षयः न भवेत्। केषां संक्षयः न भवेत्? सर्वेषां वानराणां संक्षयः न भवेत्। सर्वेषां वानराणां संक्षयः न भवेत् इति कः वदति? सर्वेषां वानराणां संक्षयः न भवेत् इति यूथपतिः वदति। यूथपतिः किं वदति? वयं सर्वे गच्छामः इति यूथपतिः वदति। कुत्र गमनस्य वार्तां यूथपतिः कथयति? वनं गमनस्य वार्तां यूथपतिः कथयति। यूथपतिः किं कथयति? सर्वेषां संक्षयो न भवेत्, तदेतत् राजभवनं परित्यज्य वनं गच्छामः इति कथयति। अग्रिमः श्लोकः अस्ति, यतः कलहान्तानि हर्म्याणि कुवाक्यान्तञ्च सौहृदम् कुराजान्तानि राष्ट्राणि कुकर्मान्तं यशो नृणाम्। पदच्छेदः। कलहान्तानि हर्म्याणि कुवाक्यान्तं च सौहृदं कुराजान्तानि राष्ट्राणि कुकर्मान्तं यशो नृणाम्। अन्वयः। हर्म्याणि कलहन्तानि भवन्ति, सौहृदं च कुवाक्यान्तं भवति, राष्ट्राणि कुराजान्तानि भवन्ति, नृणां यशः च कुकर्मान्तं भवति। अधुना भावम् अवगच्छामः। कलहकारणेन राजभवनानां विनाशः भवति। अप्रियवार्तालापेन मित्रतायाः विनाशः भवति। राजा दुष्टः यदि भवति तर्हि राष्ट्रस्य विनाशः भवति। यदि कश्चित् मानवः कुत्सितकार्याणि करोति तर्हि तस्य नरस्य यशसः विनाशः भवति। अधुना आङ्ग्लार्थं पश्यामः। Quarrel destroys palaces. Unpleasant words destroy friendship. Wicked kings destroy the nation.
bad deeds destroy man's fame. अधुना पदपरिचयं शब्दार्थाञ्च पश्यामः। हर्म्याणि इत्यत्र हर्म्य इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् प्रासादाः। कलहान्तानि इत्यत्र कलहान्त इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् कलहात्, कलहेन वा अन्तम् अर्थात् नाशं गच्छन्ति इति। सौहृदम् इत्यत्र सौहृद इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् मित्रत्वम् अथवा मित्रता। कुवाक्यान्तम् इत्यत्र कुवाक्यान्त इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। कुत्सितवाक्यात् अथवा वाक्येन वा नाशं गच्छति इति अर्थः। राष्ट्राणि इत्यत्र राष्ट्र इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् देशाः। कुराजान्तानि इत्यत्र कुराजान्त इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति, अर्थात् कुत्सितराज्ञैः अथवा राजभिः नाशं गच्छन्ति इति। नृणाम् इत्यत्र नृ इति ऋकारान्तपुंलिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति, अर्थात् नराणाम् अथवा मनुष्याणाम्। यशः इत्यत्र यशस् इति सकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कीर्तिः अथवा यशः। कुकर्मान्तम् इत्यत्र कुकर्मान्त इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् कुत्सितकर्मभिः अथवा कार्यैः नाशं गच्छति इति। मित्राणि, अधुना अवबोधनशैलीमाध्यमेन अस्य वाक्यस्य भावम् अवगच्छामः। कलहात् कानि नष्टानि भवन्ति? कलहात् हर्म्याणि नष्टानि भवन्ति। सौहृदं कैः नष्टं भवति? सौहृदं कुवाक्यैः नष्टं भवति। राष्ट्राणि कथं नष्टानि भवन्ति? राष्ट्राणि कुराजभिः नष्टानि भवन्ति। केषां यशः कुकर्मणः नष्टं भवति? नृणां यशः कुकर्मणः नष्टं भवति। हर्म्याणि इति पदस्य विशेषणपदं किम्? हर्म्याणि इति पदस्य विशेषणपदं कलहान्तानि इति। कलहान्तानि इति पदस्य विशेष्यपदं किम्? कलहान्तानि इति पदस्य विशेष्यपदं हर्म्याणि इति। कुकर्मान्तम् इति पदस्य विशेष्यपदं किमस्ति? कुकर्मान्तम् इति पदस्य विशेष्यपदं यशः अस्ति। कुराजान्तानि इति पदस्य विशेष्यपदं किमस्ति? कुराजान्तानि इति पदस्य विशेष्यपदं राष्ट्राणि इति अस्ति। मित्राणि, एतावता वयम् आज्ञागुरूणां हि अविचारणीया इति पाठस्य प्रथमे भागे चन्द्रनामभूपतेः राजभवने राजपुत्राणां वानरैः सह क्रीडनम्, तस्मिन्नेव राजभवने बालवाहनयोग्यमेष यूथेषु जिह्वालोभेन एकस्य मेषस्य अनुमतिं विना पाकशालाप्रवेशः इति कारणेन मेषस्य सूपकाराणां च मध्ये जायमानं कलहं दृष्ट्वा वानरयूथपतिः वानरसमूहम् एकान्ते आहूय परामर्शं प्रददाति इति विषये पठितवन्तः।
अस्य पाठस्य द्वितीयभागस्य अनुशिक्षणे पुनः मिलामः। धन्यवादः।